पर्याय च वाराय च नमः प्रसाराय च सूरणाय च नमः शीर्षाय च कुरुल्याय च नमः सूषणाय च फिन्याय च नमः शिखसाय च प्राय च नमः किंपुंग शिलाय च क्षयाय च नमः कर्पजने च प्रशस्ते च नमः कृष्णे च प्रशस्ताय च नमो व्रजाय च गोष्ठाय च नमस्याय च गृहाय च नमो हृदयाय च मृषाय च नमः कटाय च गृहस्थाय च नमः शुष्काय च हृदयाय च नमः पाङ्गुभ्याय च रजस्याय च नमो लोभाय च लोपयाय च नमः उर्वयाय च सूर्भ्याय च नमः प्रणयाय च प्राणसदाय च नमः उदरणाय च विंशे च नमः कृते च वृद्धे च नमः ईश्वर कृतभ्यो गणेश कृताभ्यो नमो नमः वाहकृष्भ्यो देवानां पुंसेभ्यो नमो चिन्तकेभ्यो नमो दक्षिणेश्वरभ्यो नमो अनिहृतेभ्यः द्रापे गन्धा समस्ते रिद्रा।